श्रीगणेशाय नमः। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते स्थूलसूक्ष्ममहारौद्रे
महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोस्तुते। श्वेतांबरधरे देवी नानालंकारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्री कुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने
तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्रीकुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्रम्। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः
किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्रीकुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्रम्। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः
राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतो मुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा।
श्री कुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते।
स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेतांबरधरे देवी नानालंकारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्री कुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतो मुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने
तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्रीकुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्रम्। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतो मुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः
किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इंद्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेतांबरधरे देवी नानालंकारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्री कुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः
राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा।
श्री कुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनाशक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इन्द्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते।
स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तु ते। श्वेतांबरधरे देवी नानालंकारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तु ते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्री कुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तोमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने
तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इंद्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्री कुबेर महालक्ष्मी देव्यार्पणमस्तु। अथ श्री कुबेर स्तोत्र। कुबेरो धनदः श्रीदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनाशक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतो मुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिः समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षात् विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः
किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः समाधिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभाम्। अथ श्री महालक्ष्मी अष्टकम्। इंद्र उवाच नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मंत्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातर महालक्ष्मी नमोऽस्तुते। श्वेतांबरधरे देवी नानालंकारभूषिते जगत्स्थिते जगन्मातर महालक्ष्मी नमोऽस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेन्नित्यं महापापविनाशनं द्विकालं यः पठेन्नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदा शुभा। श्री कुबेर महालक्ष्मी देव्यार्पणमस्तु।